आसीत् बुद्धः पूर्वं राजकुमारः आसीत् वृद्धः पूर्वं युवकः आसीत् वृक्षः पूर्वम् अङ्गुरः आसीत् अद्य 23 दिनाङ्कः गुरुवासरः च अस्ति ह्यः 22 दिनाङ्कः बुधवासरः च आसीत् 23 न 23 द्वाविंशतिः न 22 अद्य रविवासरः अस्ति ह्यः शनिवासरः आसीत् अद्य शनिवासरः अस्ति ह्यः शुक्रवासरः आसीत् अद्य शुक्रवासरः अस्ति ह्यः गुरुवासरः आसीत् अद्य गुरुवासरः अस्ति ह्यः बुधवासरः आसीत् अद्य बुधवासरः अस्ति ह्यः मङ्गलवासरः आसीत् अद्य मङ्गलवासरः अस्ति ह्यः सोमवासरः आसीत् अद्य सोमवासरः अस्ति ह्यः रविवासरः आसीत् अङ्गुरः अधुना वृक्षः अस्ति युवकः पूर्वं बालकः आसीत् वाल्मीकिः पूर्वं व्याधः आसीत् गङ्गानदी भारतदेशे अस्ति सुभाष चन्द्रबोसः देशभक्तः आसीत् विश्वनाथमन्दिरं वाराणस्याम् अस्ति पुष्पं पूर्वं कलिका आसीत् विवेकानन्दस्य नाम नरेन्द्रः इति आसीत् बालकः इदानीं तरुणः अस्ति वाराणसी उत्तरप्रदेशे अस्ति। ॐ तत्सत्।